మిత్రులందరికీ నమస్కారం భక్తి సిక్స్ ఫోర్ ఫైవ్ సెవెన్ ఛానల్కు స్వాగతం సూర్యాష్టకం నమస్తుభ్యం ప్రసీద మమ భాస్కర దివాకర నమస్తుభ్యం ప్రభాకర నమోస్ సప్తరమా प्रचंडम कश्यपात्मज श्वेतपर दूर्य लोहितं लोहिता सर्वलोकपितामहं महापापहरं देवं तम सूर्य प्रणमाम्यह त्रैगुण्यं च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सुर्यं प्रणमाम्यहं बृंहितं तेजसां पुञ्जं वायुमाकाशमेव च प्रभं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम् बंधूक पुष्प संकाशं हारकुंडलभूषितं एकचक्रधरं देवं तं सूर्यं विश्वेशं विश्वकर्तारं महातेजःप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदम् महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकपठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आमिषम् अधुपानञ्च यः करोति रवेर्दिने सप्त जन्म भवेद्रोगी जन्म कर्म दरिद्रता स्त्रीतैलमधुमांसानि हस्त्यझेत्तुरवेर्दिने नव्याधिशोकदारिद्र्यं सूर्यलोकं स गच्छति इति श्रीशिव प्रोक्तम् श्रीसूर्याष्टकं सम्पूर्णम् ॐ सूर्याय नमः सर्वे जनाः सुखनो भवन्तु